मित्राणि, नमस्कारः। दशमीकक्षायाः मणिका अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं तृतीयाभ्यासस्य द्वितीयभागस्य प्रथमं भागं पठामः। अस्मिन् भागे उपपदतत्पुरुषसमासं, नैतत्पुरुषसमासं च पठामः। अधुना उपपदतत्पुरुषसमासं पठामः। अधोलिखितपर्यायवाचिनः शब्दान् पठामः। जलजं, नीरजं, वारिजं, तोयजं, अम्बुजं, अम्भोजं, वारिदाः, जलदाः, तोयदाः, नीरदाः, अम्बुदाः, अम्भोदाः, पयोदाः। वारिधिः, जलधिः, तोयधिः, अम्भोधिः, अम्बुधिः, पयोधिः। महीपः, क्षितिपः, भूमिपः, भूपः, महीपालः, क्षितिपालः, भूमिपालः, भूपालः। खगाः, विहगाः, विहङ्गमाः, द्विजा, खेचराः, अण्डजाः। महीधराः, क्षितिधराः, धरणीधराः, भूभृतः, महीभृतः, क्षितिभृतः, भूधराः इति। अत्र ध्यातव्यं यत् उपर्युक्तानि सर्वाणि उदाहरणानि उपपदतत्पुरुषस्य सन्ति। एतेषु उदाहरणेषु उत्तरपदमेव प्रधानं भवति। उपपदं नाम किम्? उपपदं नाम काचित् संज्ञा वर्तते। उपपदसमासे सर्वमपि पूर्वपदम् उपपदसंज्ञायुक्तं भवति। उपपदसमासः कः कथ्यते? उपपदसुबन्तस्य तिङ्रहितेन धातुना सह यः समासः भवति सः उपपदसमासः कथ्यते। अर्थात् उत्तरपदे क्रियायाः संक्षिप्तं रूपं प्रयुक्तं भवति, यस्य स्वतन्त्रः प्रयोगः भाषायां न क्रियते। उपपदसमासे सर्वाणि पदानि विशेषणानि भवन्ति। विशेष्यानुसारम् अत्र लिङ्गं भवति, यथा धनदः, यशोदा, शुभदम्। अत्र एका तालिका वर्तते। अस्यां तालिकायां कुत्रचित् विग्रहवाक्यानि दत्तानि सन्ति, कुत्रचित् समस्तपदानि दत्तानि सन्ति। अधुना विग्रहपदानां समस्तपदानि लिखामः, समस्तपदानां च विग्रहपदानि लिखामः। यथा जले जायते इति विग्रहवाक्यं दत्तम् अस्ति। अत्र जल इति उपपदम् अस्ति। अत्र उत्तरपदे जायते इति क्रियापदं वर्तते। जायते इति क्रियारूपं जन् धातोः अस्ति। जन् धातोः नकारस्य लोपं कृत्वा संक्षिप्तरूपं भवति ज इति। ज इति संक्षिप्तरूपस्य स्वतन्त्रप्रयोगः भाषायां कदापि न भवति। अतः जल इति उपपदेन सह अस्य समासः भवति। अधुना समस्तपदं भवति जलजम् इति। अग्रे समस्तपदं दत्तम् अस्ति तोयजम् इति। अधुना विग्रहवाक्यं लिखामः। अत्र पूर्वपदम् अर्थात् उपपदं सप्तमी विभक्त्यन्तं भवति। उत्तरपदे च जायते इति क्रियापदं भवति। अतः अस्य विग्रहवाक्यं भवति तोये जायते इति।
अग्रिमं समस्तपदं वर्तते नीरजम् इति। अस्य विग्रहवाक्यम् उपर्युक्तवाक्यसदृशम् एव भवति। नीरे जायते इति। अग्रे विग्रहवाक्यं वर्तते अम्बुनि जायते इति। अधुना अस्य समस्तपदं लिखामः। अम्बुनि जायते इत्यस्य समस्तपदं किं भवति? अम्बुनि जायते इत्यस्य समस्तपदं भवति अम्बुजम् इति। अग्रे पुनः विग्रहवाक्यं दत्तम् अस्ति अम्भसि जायते इति। अस्य समस्तपदं भवति अम्भोजम् इति। येषु सर्वेषु विग्रहवाक्येषु उत्तरपदेषु जायते इति श्रूयते। अतः समस्तपदे तस्य स्थाने ज इति श्रूयते। एवमेव मनसि जायते इति मनोजम्, शिरसि जायते इति शिरोजम् इत्यादि। वारि ददाति इति विग्रहवाक्यं वर्तते। पूर्वपदे वारि इति प्रथमाविभक्त्यन्तपदं वर्तते। उत्तरपदे च ददाति इति क्रियापदं वर्तते। ददाति इति क्रियापदं दाधातोः अस्ति। दाधातोः समस्तपदे द इति अवशिष्यते। अतः वारि ददाति इत्यस्य समस्तपदं भवति वारिदः इति। एवमेव अन्येषु पदेषु अपि अनुकरणीयम् अस्ति। जलं ददाति इति द्वितीयं विग्रहवाक्यं वर्तते। अधुना अस्य समस्तपदं लिखामः। जलं ददाति इत्यस्य समस्तपदं किं भवति? जलं ददाति इत्यस्य समस्तपदं जलदः इति भवति। पयोदः इति समस्तपदं वर्तते। पयोदः इति समस्तपदस्य विग्रहवाक्यं किं भवति? पयोदः इति समस्तपदस्य विग्रहवाक्यं पयः ददाति इति। एवमेव अम्बु ददाति इति विग्रहवाक्यस्य समस्तपदं किम्? अम्बु ददाति इति विग्रहवाक्यस्य समस्तपदं अम्बुदः इति भवति। अम्भः ददाति इति विग्रहवाक्यस्य समस्तपदं किं भवति? अम्भः ददाति इति विग्रहवाक्यस्य समस्तपदं अम्भोदः इति भवति। अस्माभिः ज्ञातं यत् उत्तरपदे ददाति इति क्रियापदं भवति तर्हि समस्तपदे तस्य स्थाने दः इति भवति। विग्रहवाक्ये यदि धीयते इति क्रियापदं भवति तर्हि समस्तपदे धिः इति भवति। यथा वारि अस्मिन् धीयते इति वारिधिः। अत्र अन्यानि अपि समस्तपदानि दत्तानि सन्ति। अधुना एतेषां विग्रहवाक्यानि लिखामः। प्रथमं समस्तपदं वर्तते जलधिः इति। अस्य विग्रहवाक्यं भवति जलम् अस्मिन् धीयते इति। द्वितीयं समस्तपदं वर्तते पयोधिः इति। अस्य विग्रहः भवति पयः अस्मिन् धीयते इति। तृतीयं वर्तते अम्भोधिः। अस्य विग्रहवाक्यं भवति अम्भः अस्मिन् धीयते इति। पश्यन्तु, अत्र सर्वत्र समस्तपदे धिः इति वर्तते। विग्रहवाक्ये धीयते इति वर्तते। एवमेव आपः अस्मिन् धीयते इति अब्धिः इति। विग्रहवाक्ये यदि उत्तरपदं पाति इति क्रियापदं भवति तर्हि समस्तपदे पाति इत्यस्य स्थाने पः इति भवति।
यथा महीं पाति इति महीपः, नॄन् पाति इति नृपः, भुवं पाति इति भूपः। येषु सर्वेषु विग्रहवाक्येषु पाति इति क्रियापदं वर्तते। अतः समस्तपदे पः इति वर्तते। एवमेव गां पाति इति गोपः इत्यादिः। विग्रहवाक्ये यदि उत्तरपदरूपेण पालयति इति क्रियापदं भवति तर्हि समस्तपदे पालयति इत्यस्य स्थाने पालः इति भवति। यथा भुवं पालयति इति भूपालः, महीं पालयति इति महीपालः, पृथिवीं पालयति इति पृथिवीपालः। येषु सर्वेषु विग्रहवाक्येषु उत्तरपदे पालयति इति क्रियापदं वर्तते। अतः समस्तपदे पालः इति उत्तरपदं वर्तते। विग्रहवाक्ये यदि उत्तरपदं पिबति इति क्रियापदं भवति तर्हि समस्तपदे पिबति इत्यस्य स्थाने पः इति उत्तरपदं भवति। यथा पादैः पिबति इति पादपः, मधु पिबति इति मधुपः इति। विग्रहवाक्ये यदि उत्तरपदं गच्छति इति क्रियापदं भवति तर्हि समस्तपदे गच्छति इत्यस्य स्थाने गः इति उत्तरपदं भवति। यथा खे गच्छति इति खगः, विहायसि गच्छति इति विहगः। विग्रहवाक्ये यदि उत्तरपदं चरति इति क्रियापदं भवति तर्हि समस्तपदे चरति इत्यस्य स्थाने चरः इति उत्तरपदं भवति। यथा खे चरति इति खेचरः, जायते स्थाने ज भवति इति पूर्वम् अस्माभिः पठितम्। अण्डात् जायते इति अण्डजः। विग्रहवाक्ये यदि उत्तरपदं धारयति इति क्रियापदं भवति तर्हि समस्तपदे धारयति इत्यस्य स्थाने धरः इति उत्तरपदं भवति। यथा महीं धारयति इति महीधरः। एवमेव अन्येषाम् अपि भवति। एवमेव उत्तरपदे जानाति इति भवति तर्हि तस्य स्थाने ज्ञः इति भवति। यथा सर्वं जानाति इति सर्वज्ञः, विशेषं जानाति इति विशेषज्ञः, अल्पं जानाति इति अल्पज्ञः। एवमेव उत्तरपदे करोति इति क्रियापदस्य स्थाने करः इति भवति। यथा निशां करोति इति निशाकरः, दिनं करोति इति दिनकरः, प्रभां करोति इति प्रभाकरः। अधोलिखितपदेषु उपपदतत्पुरुषस्य उदाहरणानि सन्ति। अधुना तानि उदाहरणानि रेखाङ्कितानि कुर्मः। प्रथमं पद्यम् समुद्वहन्तः सलिलातिभारम् बलाकिनो वारिधरो नदन्तः महत्सु शृङ्गेषु महीधराणाम् विश्रम्य विश्रम्य पुनः प्रयान्ति। अस्मिन् पद्ये वारिधरो महीधराणाम् इत्येते द्वे उपपदसमस्तपदे स्तः। अत्र धारयति इति क्रियापदस्य स्थाने धरः इति कृतम् अस्ति। द्वितीयं पद्यम् यदा किञ्चिद्नोऽहं द्विप इव मदान्धः समभवम्
तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः। यदा किञ्चित् किञ्चिद्बुधजनसकाशादधिगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। अस्मिन् पद्ये किञ्चिज्ञः सर्वज्ञः इत्येते द्वे उपपदसमस्तपदे स्तः। अत्र जानाति इति क्रियापदस्य स्थाने ज्ञः इति कृतम् अस्ति। तृतीयं पद्यं सौख्यदं शुभदं भूयात् नवं वर्षसुमङ्गलम्। अस्मिन् पद्ये सौख्यदं शुभदम् इति समस्तपदं द्वयं वर्तते। अत्र ददाति इति क्रियापदस्य स्थाने दम् इति कृतम् अस्ति। नैतत्पुरुषसमासः। अधुना वयं तत्पुरुषसमासस्य द्वितीयं भेदं पठामः। द्वितीयः भेदः वर्तते नैतत्पुरुषसमासः इति। नैतत्पुरुषसमासः कः उच्यते? यस्य समासस्य विग्रहवाक्ये पूर्वपदं न इति भवति सः नैतत्पुरुषसमासः उच्यते। नैतत्पुरुषसमासः निषेधार्थकः भवति। यथा न मतम् अमतम्। समस्तपदे तु पूर्वपदं न इति न दृश्यते। पश्यन्तु, न इति विग्रहपदात् परे यदि कश्चन व्यञ्जनवर्णः भवति तर्हि न इत्यस्य स्थाने अ इति भवति। यथा न मतम् इति विग्रहपदं वर्तते। अत्र न इति पूर्वपदं वर्तते। मतम् इति उत्तरपदं वर्तते। उत्तरपदस्य आदौ म इति व्यञ्जनवर्णः वर्तते। अतः नकारस्य स्थाने अकारः भवति। अधुना अमतम् इति समस्तपदं भवति। यदि उत्तरपदस्य आदौ कश्चन स्वरवर्णः भवति तर्हि न स्थाने अन् भवति। यथा न अश्वः अनश्वः इति। अत्र न इति पदात् परे अश्वः इति पदं वर्तते। अश्वः इति पदे आदिवर्णः अ इति अस्ति। अतः न स्थाने अन् इति भवति। अधुना समस्तपदं भवति अनश्वः इति। अधुना अधोलिखितानि विलोमपदानि पठामः। कास्तम्भे यानि पदानि सन्ति तेषां खस्तम्भे विलोमपदानि लिखितानि सन्ति। पश्यन्तु, एके इत्यस्य विलोमपदं वर्तते अनेके। विद्या इत्यस्य विलोमपदं वर्तते अविद्या। सत्यम् इत्यस्य विलोमपदं वर्तते असत्यम्। सत् इत्यस्य विलोमपदम् असत्। ध्रुवम् इत्यस्य विलोमपदम् अध्रुवम्। आगतः इत्यस्य विलोमपदं वर्तते अनागतः इति। अत्र खस्तम्भे यानि पदानि सन्ति तानि समस्तपदानि सन्ति। एतेषु पदेषु नैतत्पुरुषसमासः वर्तते। यथा न एके अनेके इति। अत्र न इत्यस्य स्थाने अन् भवति इति अस्माभिः पूर्वमेव पठितं खलु। अतः अनेके इति समस्तपदं भवति। एवमेव न विद्या अविद्या इति। अधुना अधोलिखितविग्रहपदानि पठित्वा समस्तपदानि रचयामः। समस्तपदं यदा कुर्मः तदा स्मरणे भवेत् यत् व्यञ्जनवर्णे परे न स्थाने आ भवति, स्वरे परे च अन् इति भवति इति। यथा न मतम्। अत्र नकारात् परे म इति व्यञ्जनवर्णः अस्ति। अतः
अत्र न स्थाने अ भवति। अधुना समस्तपदं भवति अमतम् इति। द्वितीयं विग्रहपदं वर्तते न विज्ञातम् इति। अस्य समस्तपदं भवति अविज्ञातम् इति। अग्रिमं विग्रहपदं वर्तते न दृष्टम् इति। अस्य समस्तपदं किं भवति? अस्य समस्तपदम् अदृष्टम् इति। एवमेव न परीक्षितम् अपरीक्षितम्, न श्रुतम् अश्रुतम्, न पठितम् अपठितम्, न धार्मिकः अधार्मिकः इति समस्तपदं भवति। अग्रिमं विग्रहपदं वर्तते न ऋतम् इति। अस्य समस्तपदं भवति अनृतम् इति। अत्र न स्थाने अन् किमर्थम्? अस्माभिः पूर्वमेव पठितं खलु, यदा नकारात् परे स्वरवर्णः भवति तदा न स्थाने अन् इति भवति। अतः अनृतम् इति समस्तपदं भवति। एवमेव न उपस्थितः इत्यस्य अनुपस्थितः इति, न आदरः इत्यस्य अनादरः इति समस्तपदं भवति। अधुना अधोलिखितसूक्तिषु नैतत्पुरुषस्य उदाहरणानि रेखाङ्कितानि कुर्मः। न अनृतं ब्रूयात् इति प्रथमा सूक्तिः वर्तते। अत्र अनृतम् इति पदे नैतत्पुरुषसमासः वर्तते। अस्य विग्रहपदं भवति न ऋतम् इति। अविवेकः परमापदां पदम् इति द्वितीया सूक्तिः वर्तते। अत्र अविवेकः इति पदे नैतत्पुरुषसमासः वर्तते। अस्य विग्रहपदं भवति न विवेकः। न अपरीक्षितम् अभिनिविशेत् इति तृतीया सूक्तिः वर्तते। अत्र अपरीक्षितम् इति पदे नैतत्पुरुषसमासः वर्तते। अस्य विग्रहपदं भवति न परीक्षितम् इति। किं हेयम् अकार्यम् इति चतुर्थी सूक्तिः वर्तते। अत्र अकार्यम् इति पदे नैतत्पुरुषसमासः वर्तते। अस्य विग्रहपदं भवति न कार्यम् इति। किं जीवितम् अनवद्यम् इति पञ्चमी सूक्तिः वर्तते। अत्र अनवद्यम् इति पदे नैतत्पुरुषसमासः वर्तते। अस्य विग्रहपदं भवति न आवद्यम् इति। एतान्यपि वाक्यानि पश्यामः। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्। एतद्वाक्यम् अस्माभिः वाङ्मयं तपः इति पाठे पठितम्। अस्मिन् वाक्ये समस्तपदानि कानि सन्ति? अनुद्वेगकरं प्रियहितम् इति समस्तपदे स्तः। अनुद्वेगकरम् इत्यत्र नैतत्पुरुषसमासः, प्रियहितम् इत्यत्र चतुर्थी तत्पुरुषसमासः च वर्तते। नास्ति सत्यसमं तपः। एतदपि वाक्यं वाङ्मयं तपः इति पाठे एव वर्तते। अस्मिन् वाक्ये समस्तपदं वर्तते सत्यसमम् इति। सत्येन समं सत्यसमम् इति तृतीया तत्पुरुषसमासः। एतेषां कलहो न वानराणां हिताय। एतद्वाक्यम् आज्ञागुरूणां हि अविचारणीया इति पाठे वर्तते। वानराणां हिताय इति विग्रहवाक्यस्य समस्तपदं भवति वानरहिताय इति। षष्ठी तत्पुरुषसमासः। मदोद्धताः कपयः प्रहस्य अवदन्। एतदपि वाक्यम् आज्ञागुरूणां हि अविचारणीया इति पाठे वर्तते। अस्मिन् वाक्ये समस्तपदं वर्तते मदोद्धताः इति।
मदेन उद्धताः मदोद्धताः इति तृतीया तत्पुरुषसमासः। अविचलं ध्यानमग्नः स्थितप्रज्ञ इव तिष्ठामि। एतद्वाक्यं रमणीया हि सृष्टिः एषा इति पाठे अस्माभिः अधीतं स्मरन्ति खलु? अस्मिन् वाक्ये ध्यानमग्नः इति पदे तत्पुरुषसमासः वर्तते। जानन्ति किम् अस्य विग्रहवाक्यं कथं भवति इति? ध्याने मग्नः ध्यानमग्नः इति सप्तमी तत्पुरुषसमासः वर्तते। अस्माभिः अधीतं यत् नैतत्पुरुषसमासः निषेधार्थकः वर्तते। नैतत्पुरुषस्य पूर्वपदं न भवति। नकारस्य स्थाने अकारः भवति। स्वरात् पूर्वं न स्थाने अन् भवति इति। अनेन सह तृतीयाध्यायस्य द्वितीयः भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।